यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयावरेति भक्तप्रियेति भवलुण्ठनको विदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथ्वीभारणासो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्ययाचे भवन्तमेकान्तं यन्तमर्थम् अविस्मृतिः त्वच्चरणारविन्दे भवे भवेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोः द्वन्द्वमद्वन्द्वहेतो कुम्भीर्वागं गुरुमपि हरे नारकं नावनेतुम् रम्या रामा मृदुतनुलता नन्दने नाविरन्तुम् भावे भावे हृदय भवने भावयेयम् भवन्तम् नासाधर्मेण वसुनिचये नैव कामोपभोगे यद्यद्भव्यम् भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यम् मम बहुमतम् जन्म जन्मान्तरेऽपि त्वत्पादाम्बोरुहयुगता निश्चला भक्तिरस्तु दिवि वा भुवि वा मम सुवासो नरके वा नरकान्तकप्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्ण त्वदीय पदपङ्कज पञ्चरान्तम् अद्यैव मे दिशतु मानसराजहंसः प्राणप्रयाण समये कपवादपित्तैः कण्ठावरोदनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजम् नन्दगोपदनयं परात्परम् नारदादिमुनि वृन्दवन्दितम् करचरण सरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचिव्याकुले गारमागे हरिसरसि विधाव्याप्रिय तेजो जलौकम् भवमनुपरिकिन्नः केतमद्य त्यजामि सरसि जनयने सशङ्खचक्रे गुरभिरिमा विरमस्वचित्तरन्तुम् सुखतरमपरम् न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामिश्चिरं यातना नामिनः प्रभवन्ति परिभवस्वामिननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायेत्
व्यसनापनोदनकरो दासस्य किं न क्षमः चरदिगतानां द्वन्द्ववाताहतानां सुखदुरितकलत्रत्राणाभारार्जितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुबोधो नराणां भवजलधिमगाधं दुस्तरं निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वं सरसिज दृशिदेवे तावकी भक्तिरेका नरकविधिनिषण्णा तारयिष्यत् अवश्यम् कृष्णातो ये मदनपवनोद्भूतमोर्मिमाले दारावत्ते तनय सहजग्राह संगाकुलेश संसाराख्ये महति जलदौ मज्जतां न स्निग्धामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मासौषं श्राव्यबन्धं तव चरितमुपास्यान्यदा ज्ञानघातं मास्माशं माधव स्वामपि भुवनपते चेतसा बन्धुवान्नान् मा भुवं अपर्याद्वतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं गुणरिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमच्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकयन् लोचनद्वय हरे गच्छामृयुग्मालयं जिग्रग्राण मुकुन्द पाद तुलसी मूर्धन्नम अधोक्षजम् मूर्धन्नम अधोक्षजम् हे लोकाः शृणुत प्रसूतिमरणव्याधे चिकित्सामिमां योगज्ञा समुदाहरन्ति मुनयो याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमाद्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमहाबहुनिबहुलम् सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रं सप्रणवपुत्रनामसहितं प्रावर्तयध्वं वयांसि कणिकाः फल्गुस्फुलिङ्गो नरः तेजो निःश्वसनं मरुदत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः सहस्रासुराः तिष्ठे यत्र सतावको विजयते भूमावधूतावधिः पदेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयने नोर्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दैर्गलध्यानामृतस्वादिनाम् अस्माकं सरसीरुहाक्षसततम् जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे
पालय बलं जानामि न त्वां विना भक्तापाय भुजङ्गकारुणमणिः त्रैलोक्यरक्षामणिः गोपीमोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यत्कान्तामणि रुक्मिणी गणकुशद्वन्द्वैकभूषामणिः श्रेयो निर्दिशदनो गोपाल चूडामणिः चतुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् संसारोत्तारमन्त्रं समुपचिततमस्सङ्गनिर्याणमन्त्रं सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रं जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जगत्साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिजगतां सञ्जीवनैकौषधम् भक्ताभ्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयप्राप्तिकरौषधम् पिब मनः आम्नाय व्यसनान्यरण्यरुदितम् वेदप्रकाण्यग्रहम् वेदश्चेतपराणि भूतविदय सर्वे हुतं भस्मनि नामवगाहनानि च रजस्नानं विना संस्कृतिः विजयते देवस्य नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यं केचिदं पूर्वं वाक्प्रवृत्तान्न तस्मिन् तेन प्राप्तं गर्भवासादिति दुःखं मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव तद्भृत्य भृत्य परिचारक भृत्य भृत्यस्य भृत्य इति मां स्वरलोकनाथ नाथेन पुरुषोत्तरे जगतां एकाधिके चेतसा सेति स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषागमं कतिपयग्रामेश कल्पान्तकं सेवाये हृदयामहे नरमहो मूकावरागावयम् वदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सदां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि शरीरं परिणामपेसरम् पतत्यवश्यं सतसन्ति जज्जलम् मुषदैः तुष्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब करवरसुदाते तनुजो विरुचिः वेदस्तवसुरगणो भृत्यवर्गप्रसादः मुक्तिर्माया जगदविकलम्
तावकी देवकी ते माता मित्रं बलरिपुसुतं त्वय्यन्योन्यन्न जाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णेनामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः देव समुद्दितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व मां तथा प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपा परमकारुणिकखिलत्वं संसार सागर निमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलम् स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माशंकरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदम् ते यान्ति सुखिनं परमां वैष्णवी क्षीरसागर तरंग श्रीकरा सारदारकित चारुमूर्तये भोगि भोग शयनीय सायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रीधरौ कविलो कवीरो मित्रे द्विजन्मवर पद्मसरावभूता शरणाम्बुज षट्पदेन राज्ञागता पृथिव्यां कुलशेखरेण पृथिव्यां कुलशेखरेण